श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डं षण्णवतितमः सर्गः। चित्रकूटरम्यसानुनि वैदेह्या समं विहरमाणो रामो अकस्मात् सूर्योलोकरोधि रजो दृष्ट्वा महान्तं कोलाहलं च श्रुत्वा कुत एतदिति जिज्ञासुना तेन प्रेषितो लक्ष्मण आकाशचुम्बि वृक्षग्रामारुह्य कोविदारब्धचाङ्कितनायकं सेनासमूहमवलोक्यास् जिज्ञासुः प्राप्तोऽयं भरतो मया हन्यत इति संरम्भसम्भ्रान्तो रामं बभाषे। तां तदा दर्शयित्वा तु मैथिलीं गिरिनिम्नगां निशसाद गिरिप्रस्ते सीतां मां सेन छन्दयन् इदं मेद्यमिदं स्वादु निष्ठप्रामिदमग्निनाम् एवमास्ते स धर्मात्मा सीतया सह राघवः। तथा तत्रासतस्तस्य भरतस्योपयायिनः सैन्यरेणुश्च शब्दश्च प्रादुरास्तां नभस्पृशौ। एतस्मिन्नन्तरे त्रस्ताः शब्देन महता ततः अर्दिता यूथपास्मत्ताः स्वपूता दुद्रुवुर्दिशः सतं सैन्यं समुद्धत्तं शब्दं शुश्राव राघवः। तांश विप्रधृतान् सर्वान् यूतपानव अवैक्षत तांश विप्रधृतान् दृष्ट्वा तं च श्रुत्वा महास्वनम् उवाच राम सौमित्रीं लक्ष्मणं दीप्त तेजसं हन्त लक्ष्मण पश्येह सुमित्रा सुप्रजा त्वया भीमस्तनित गम्भीरं तुमुल श्रूयते स्वनः। राजयूतानि वारण्ये महिषा वा महावने वित्रासिता मृगा सिंहै सहसा प्रदृता दिशः। राजा वा राजपुत्रो वा मृगया मठते वने अन्यद्वा श्वापदं किञ्चित् सौमित्रे ज्ञातुमर्हसि। मुद्रुश्चरो गिरिश्चायं पक्षिणामपि लक्ष्मणां सर्वमेतद्यथा तत्तद्वा अभिज्ञातुमिहार्हसि। सलक्ष्मणस्सन्त्वरितः सालमारुह्य पुष्पितं प्रेक्षमाणो दिशः सर्वाः पूर्वां दिशमवैक्षत। उदङ्घ्रुमुखः प्रेक्षमाणो ददर्श महतीं च मूं गजाश्वरतः संबादां यत्तैर्युक्तां पदातिभिः। रामश्वरत सम्पूर्णां रथध्वजभि विभूषितां शशंससेनां रामाय वचनं चेदमब्रवीत्। अग्निसंशमयत्वार्यः सीता च भजतां गुहां सज्जं कुरुष्व चापं च शरांश कवचं तथा। तं रामः पुरुषव्याघ्रो लक्ष्मणं प्रत्युवाचः अङ्गावेक्षस्व सौमित्रे कस्मे मां मन्यसे च मूं। एवमुक्तस्तु रामेण लक्ष्मणो वाक्यमब्रवीत्। दिदक्षन्निव तां सेनां ऋषिदः पावको यथा सम्पन्नं राज्यमिच्छन्स्तु व्यक्तम् प्राप्याभिषेचनम् आवां हन्तुं समप्येति कैकेया भरतस्तुतः। एष वै सुमहात् श्रीमान् विटपि सम्प्रकाशते विराजत्युज्ज्वलस्कन्दः विराजत्युज्ज्वलस्कन्दः कोविदारध्वजोरथे
भजन्त्येते यथा कामम् अश्वानारुह्य शीघ्रघान्। एते भ्राजन्ति संहृष्टा गजानारुह्य साधिनः। गृहीतधनुषा वावां गिरिं वीर श्रयावहे। अथवेहैव तिष्ठावः सन्नद्धावुद्य तायुधौ। अपि नौ वशमागच्छेत् कोविदारध्वजोरणे। अपि द्रक्ष्यामि भरतं यत्कृते व्यसनं महत्। त्वया राघव सम्प्राप्तं सीतया च मया तथा। यन्निमित्तं भवान् राज्याच्युतो राघव शाश्वतात्। सम्प्राप्तो अयमरि अरिर्वीर भरतो वध्य एव हि। भरतस्य वधे दोषं नाहं पश्यामि राघव। पूर्वापकारिणं हत्वा न ह्य धर्मेण युज्यते। पूर्वापकारी भरतस्त्यागो धर्मश्च राघव। एतस्मिन् निहते कृत्स्नामनुषाधि वसुन्धराम्। अद्य पुत्रं हतं सङ्ख्ये कैकेयी राज्यकामुका। मया पश्येत् सुदुःखार्था हस्तिभिर्नामिव ध्रुमं। कैकेयीं च वदिष्यामि सानुबन्धान् सबान्धवान्। कलुषेणाद्य महता मेदिनी परिमुच्यताम्। अद्येमं संयतं क्रोधं मसत्कारं च मानद। मोक्ष्यामि शत्रुसैन्येषु कक्षेष्विव हुताशनम्। अद्यैवं चित्रकूटस्य काननं निशितैः शरैः। छिन्दच्छत्रुशरीराणि करिष्ये शोणितोक्षितं। शरैर्निभिन्न हृदयान् कुञ्जरांस्तुरगांस्तथा। श्वपदा परिकर्षन्तु नरांश निहतान् मया। शराणां धनुषश्चाहम् अनृणो अस्मिन् महावने। ससैन्यं भरतं हत्वा भविष्यामि न संशयः। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे षण्णवतितमः सर्गः।